హలో హలో ఆకెళ్ళే కృష్ణప్రసాద శర్మ గారు రుద్రయాగం దగ్గరికి రావాలి. ఆకెళ్ళే కృష్ణప్రసాద శర్మ గారు. अभी सभी ऋत्विज लोगों को विज्ञप्ति है, आज नवाक्षरी जप करना है। हर व्यक्ति 4000 नवाक्षरी जाप करना है। इधर बैठे इसको बुलाइए, थोड़ा बैठने में थोड़ा पूर्वाभिमुख करके बैठिए करके बोला हूँ। थोड़ा इधर बैठ जाइए, उधर कितना। ऋत्विज लोगों को विज्ञप्ति है, कृपया सभी लोग 4000 नवाक्षरी जाप करना है। एक एक ऋत्विज लोग 4000 नवाक्षरी जाप करना है। अब तो पारायण नहीं है, एकदम नवाक्षरी जप आराम से श्रद्धा से कीजिए। ఋత్వికులకు విజ్ఞప్తి, ఈరోజు 4000 నవాక్షరి జపాన్ని చేయాలి. ఇప్పుడు పారాయణం ఏది లేదు, నవాక్షరి నవారణ జపాన్ని 4000 సార్లు ఒక్కొక్కరు చేయాలి. मैं क्या करूं, लाइफ में क्या बोलना है वो आएगा। ಋತ್ವಿಜರಲ್ಲಿ ವಿನಂತಿ, त्वा गणपतिं गणपतिगो हवामहे, गणपतिमिति गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् उपमश्रवस्तममित्युपमश्रवः तमं ज्येष्ठराजं ब्रह्मणा, ज्येष्ठराजमिति ज्येष्ठा राजं ब्रह्मणा ब्रह्मणः ब्रह्मणस्पते पता आनः न शृण्वन्नोतिभिः ऊतिभिः सीदा ऊतिभिरित्युतिभिः सीदसादनं सादनमिति सादनं नमस्ते ते रुद्रा मन्यवे मन्यव उतो ते उतो इत्युतो ईशवे इषवे नमः नमो नमः नमस्ते अस्तु धन्वने वने बाहुभ्यामुत बाहुभ्यामिति बाहुभ्या उत ते नमः नम इति नमः त इषुः शिवतमा शिवतमा शिवं शिवतमेति शिवतमा शिवं बभूव बभूवते ते धनुः धनुरिति धनुः शिवाशरव्या रव्याया या तव तवतया तया नः रुद्रमृडया येति मृडया या ते रुद्रशिवा तनूरघोरा घोरा पापकाशिनी अपापकाशिनीत्यपापकाशिनी नस्तनुवा शन्तमया गिरिशन्ताभि अभिचाकशीः यामिषुं गिरिशन्तहस्ते हस्ते बिभर्षि हर्षस्तवे अस्तव इत्यस्तवे
गिरित्रतां गिरित्र तां कुरु रुमा माहि गुंसेः से पुरुषं पुरुषं जगत् जगदिति जगत् शिवेन वचसा सात्वा त्वा गिरिशा गिरिशाच्छा अच्छा वदामसि वदामसीति वदामसि यथा नः सर्वमित् जगत् जगदयक्ष्मम् सुमना असत् असदित्यसत् अवोचदधिवक्ता अधिवक्तेत्यधिवक्ता दैव्योऽभिषक् अहीगुश्च सर्वाञ्जम्भयन् सर्वाश्च यातु धान्य इति यातु धान्यः यस्ताम्रः अरुण उत बभ्रुः सुमङ्गलः ये च इमागो रुद्राः अभितो दिक्षु श्रिताः सहस्रशः सहस्रश इति सहस्रशः एषा गुहेडः इमः इति महे यो वसर्पति अवसर्पतीत्यवसर्पति नीलग्रीव इति नीलग्रीवः उतैनं गोपा अदृशन् अदृशन्नदृशन् उदहार्य इत्युदहार्यः एनं विश्वा भूतानि सह दृष्टो मृडयाति न इति नः अस्तु नीलग्रीवाय नीलग्रीवायेति नीलग्रीवाय सहस्राक्षायेति सहस्राक्षाय अथो ये अस्य सत्त्वानोऽहं तेभ्यो करं नम इति नमः मुञ्चधन्वनः त्वमुभयोः आर्त्नियोर्ज्यामिति याश्च ते हस्ते इषवः परा भगवः भगव इति भगवः वदत्यधनुः धनुस्त्वं सहस्राक्षशतेषुधे शतेषुध इति शतायुषुधे निशीर्येति निशीर्य मुखा शिवः न सुमनाः सुमना इति सुमनाः विज्यन् धनुः धनुः कपर्दिनः विशल्यो बाणवान् बाणवागो उत उदेत्युत अस्येषवः आभुरस्य निषङ्गधिरिति निषङ्गधिः ते हेतिः मेढुष्टमहस्ते हस्ते बभूव ते धनुः तयास्मान् विश्वतस्त्वम् अयक्ष्मया परि भुजेति भुजा ते अस्तु आयुधाय न तताय
अनाततायेत्यनातताय धिष्णवैति धिष्णवे उभाभ्यामुत ते नमः बाहुभ्यां तव तव धन्वने परिते धन्वनो हेतिः अस्मान् वृणक्तु विश्वतः विश्वद इति विश्वतः अथो इत्यथो इषुधिस्तव शुद्धिरिति शुद्धि तवारे आरे अस्मद् अस्मन्नि धेहितं तमिदितं नमो हिरण्यबाहवे हिरण्यबाहवे से नान्ये हिरण्यबाहव इति हिरण्यबाहवे नान्ये दिशा सेनान्य इति सेनान्ये दिशाञ्च सपदये पतये नमः नमो नमः वृक्षेभ्यो हरिकेशेभ्यः हरिकेशेभ्यः पशूनां हरिकेशेभ्य इति हरिकेशेभ्यः पशूनां पतये पदये नमः नमो नमः नमः सस्पिञ्जराय पिञ्जराय त्विषीमते विषीमते पथीनां विषीमत इति त्विषीमते पथीनां पदये पतये नमः नमो नमः बभ्लुषाय विव्याधिने विव्याधिन इति विव्याधिने पतये नमः नमो हरिकेशाय हरिकेशायोपवीतिने हरिकेशायेति हरिकेशाय उपवीतिने पुष्टानाम् उपवीतिन इत्युपवीतिने पुष्टानां पतये पतये नमः नमो नमः नमो भवस्य भवस्य हेत्यै हेत्यै जगता तां पतये पतये नमः नमो नमः नमो रुद्राय रुद्राय तताविने आतताविने क्षेत्राणाम् तताविन इत्या तताविने क्षेत्राणाम् पतये पतये नमः नमो नमः सूताय हन्द्याय अन्ध्याय वनानां वनानाम् पतये पतये नमः नमो नमः रोहिताय स्थपतये वृक्षाणाम् पतये नमो नमः मन्त्रिणे वाणिजाय कक्षाणाम् पतये नमो नमः भुवन्तये वारिवस्कृताय वारिवस्कृतायेति वारिवः कृताय पतये नमः नम उच्चैर्घोषाय घोषाय क्रन्दयते उच्चैर्घोषायेत्युच्चैः घोषाय आक्रन्दयते बत्तीना आक्रन्दयत इत्याक्रन्दयते बत्तीनां पतये पतये नमः नमो नमः नमः कृत्स्नवीताय कृत्स्नविताय धावते कृत्स्नवीतायेति कृत्स्नवीताय धावते सत्त्वना सत्त्वनां पतये पतये नमः नम इति नमः सहमानाय निव्याधिने निव्याधिन इति निव्याधिने आव्याधिनीनामित्याव्याधिनीनां नमो नमः ककुभाय निषङ्गिणे निषङ्गिण इति निसङ्गिने पतये नमः नमो निषङ्गिणे निषङ्गिण इति निसङ्गिने इषुधिमत इति इषुधिमते पतये नमः नमो वञ्चते परिवञ्चते स्तायूनां स्तायूनां पतये नमो नमः निचेरवे परिचराय परिचरायारण्यानां
अरण्यानां पतये नमो नमः सृकाविभ्यो जिघागुंसद्भ्यः जिघागुंसद्भ्यो मुष्णतां पतये नमो नमः असिमद्भ्यो नक्तं चरद्भ्यः चरद्भ्य इति चरतुभ्यः प्रकृन्तानामिति प्राकृन्तानां नमो नमः पुष्णीशिने गिरिचराय गिरिचरायेति गिरिचराय पतये नमः नम इषुमद्भ्यः इषुमद्भ्य इति इषुमतुभ्यः धन्वाविभ्य इति धन्वाविभ्यः वो नमः नम आतन्वाणेभ्यः आतन्वाणेभ्य इत्यातन्वाणेभ्यः प्रतिदधानेभ्य इति प्रतिदधानेभ्यः वो नमः नम आयच्छद्भ्यः आयच्छद्भ्य इत्यायच्छतुभ्यः विसृजद्भ्य इति विसृजतुभ्यः वो नमः नमोऽस्यद्भ्यः अस्यद्भ्य इत्यस्यतुभ्यः विद्यद्भ्य इति विद्यतुभ्यः वो नमः नम आसीनेभ्यः शयानेभ्यश्च वो नमः नमः स्वपद्भ्यः स्वपद्भ्य इति स्वपतुभ्यः जाग्रद्भ्य इति जाग्रतुभ्यः वो नमः नमस्तिष्ठद्भ्यः तिष्ठद्भ्य इति तिष्ठतुभ्यः धावद्भ्य इति धावतुभ्यः वो नमः नमः सभाभ्यः सभापतिभ्यश्च च वः नमो नमः अश्वेभ्योऽश्वपतिभ्यः अश्वपतिभ्य इत्यश्वपतिभ्यः वो नमः नम आव्याधिनीभ्यः आव्याधिनीभ्य इत्याव्याधिनीभ्यः विविध्यन्तेभ्य इति विविध्यन्तेभ्यः वो नमः नम उगणाभ्यः तृगोहतेभ्यश्च वो नमः नमो गृत्सेभ्यः गृत्सपतिभ्यश्च च वः नमो नमः व्रातेभ्यो व्रातपतिभ्यः व्रातपतिभ्य इति व्रातपतिभ्यः वो नमः नमो गणेभ्यः गणपतिभ्यश्च च वः नमो नमः विरूपेभ्यो विश्वरूपेभ्यः विश्वरूपेभ्यश्च च वः नमो नमः महद्भ्यः क्षुल्लकेभ्यः क्षुल्लकेभ्यश्च वो नमः नमो रथिभ्यः रथिभ्य इति रथेभ्यः च वः नमो नमः रथेभ्यो रथपतिभ्यः रथपतिभ्य इति रथपतिभ्यः वो नमः नमः सेनाभ्यः सेनानिभ्यश्च च वः नमो नमः क्षत्रुभ्यः संग्रहीतृभ्यः संग्रहीतृभ्यश्च च वः
नमो नमः तक्षभ्यो रथकारेभ्यः रथकारेभ्यश्च च वः नमो नमः कुलालेभ्यः कर्मारेभ्यः च वः नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यः च वः नमो नमः इषुकृद्भ्यो धन्वकृद्भ्यः धन्वकृद्भ्यश्च च वः नमो नमः मृगयुभ्यः श्वनिभ्यः श्वनिभ्यश्च च वः नमो नमः श्वभ्यः श्वपदिभ्यः श्वपदिभ्यश्च च वः नम इति नमः भवाय च रुद्राय च नमः शर्वाय च पशुपतये पशुपतय इति पशुपतये नमो नीलग्रीवाय नीलग्रीवायेति नीलग्रीवाय शितिकण्ठाय च नमः कपर्दिने च व्युत्तकेशाय च नमः सहस्राक्षाय च शतधन्वने शतधन्वन इति शताधन्वने नमो गिरिशाय च शिपिविष्टाय शिपिविष्टायेति शिपिविष्टाय नमो मीढुष्टमाय मीढुष्टमायेति मीढुः तमाय इषुमते च नमः ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमः वृद्धाय च संवृध्वने च नमः अग्र्याय च प्रथमाय च नम आशवे चाजिराय च नमः शीघ्रियाय च शीभ्याय च नम ऊर्म्याय चावस्वन्याय अवस्वन्यायेत्यवस्वन्याय नमः स्रोतस्याय च द्वीप्याय चेति च ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय पूर्वजायेति पूर्वजाय अपरजाय च नमः मध्यमाय च अपगल्भाय च नमः जघन्याय च बुद्धियाय च नमः सोऽभ्याय च प्रतिसर्याय प्रतिसर्यायेति प्रतिसर्याय नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय चावसान्याय अवसान्यायेत्यवसान्याय नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च चाशुरथाय आशुरथायेत्याशुरथाय नमः शूराय चावभिन्दते अवभिन्दत इत्यवभिन्दते नमो वर्मिणे च वरूथिने च नमः बिल्मिने च
कवचिने च नमः श्रुताय च श्रुतसेनाय श्रुतसेनायेति श्रुतासेनाय नमो दुन्दुभ्याय चाहनन्याय आहनन्यायेत्याहनन्याय नमो धृष्णवे च प्रमृषाय प्रमृषायेति प्रमृषाय नमो दूताय च प्रहिताय प्रहितायेति प्रहिताय नमो निषङ्गिणे निषङ्गिन इति निषङ्गिने इषुधिमते च नमः तीक्ष्णेशवे चायुधिने च नमः स्वायुधाय च सुधन्वने सुधन्वन इति सुधन्वने नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमः नाद्याय च वैशन्ताय च नमः कूप्याय चावट्याय च नमः वर्ष्याय च अवर्ष्याय च नमो मेघ्याय च विद्युत्याय विद्युत्यायेति विद्युत्याय नम ईध्र्याय चातप्याय आतप्यायेत्यातप्याय नमो वात्याय च रेश्म्याय च नमः वास्तव्याय च वास्तुपाय च चेति च सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय अग्रे वधायेत्यग्रे वधाय दूरे वधाय च नमः हन्त्रे च हनीयसे च नमो वृक्षेभ्यः हरिकेशेभ्यो नमः नमस्ताराय नमः शम्भवे शम्भव इति शम्भवे मयो भवे च नमः शङ्कराय च मयस्कराय मयस्करायेति मयः कराय नमः शिवाय च शिवधराय शिवधरायेति शिवधराय नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च अवार्याय च नमः प्रतरणाय प्रतरणायेति प्रतरणाय उत्तरणाय च नमः आतार्याय च चालाद्याय आलाद्यायेत्यालाद्याय नमः षष्प्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च चेति च हिरण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमः गोष्ठ्याय च गृह्याय च नमः
तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय गह्वरेष्ठायेति गह्वरेस्थाय नमो हृदयाय च निवेश्याय निवेश्यायेति निवेश्याय नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्म्याय च नमः पर्ण्याय च पर्णशद्याय पर्णशद्यायेति पर्णशद्याय नमोपगुरमाणाय अपगुरमाणायेत्यपगुरमाणाय अभिघ्नते च नमः आखिदते च प्रखिदते प्रखिदत इति प्राखिदते नमो वः किरिकेभ्यो देवानां हृदयेभ्यो नमः विक्षीणकेभ्यो नमः नमो विचिन्वत्केभ्यः विचिन्वत्केभ्य इति विचिन्वत्केभ्यः आनिर्हतेभ्यो नमः नमामिवत्केभ्यः द्रापे अन्धसः पते दरिद्रत् नीललोहितेति नीलालोहिता पुरुषाणामेषां पशूनां भेर्मा अरोमो मो इति मो किञ्चन आममदित्याममत् ते रुद्रा शिवा तनूः शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजीतया नो मृडा जीवस इति जीवसे रुद्राय तवसे कपर्दिने क्षयद्वीराय क्षयद्वीरायेति क्षयतु वीराय भरामहे मतिं यथा नः शमसत् द्विपदे चतुष्पदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन् अनातुरमित्यनातुरं नो रुद्रा उत नः मयस्कृधि क्षयद्वीराय नमसा नमसा विधेम त इति ते शञ्च योश्च मनुरायजे आयज इत्यायजे तदश्याम तव रुद्र प्रणीता विधि प्रणीतौ नो महान्तम् उत्तमा नो अर्भगम् मानः उक्षन्तमुता मानः उक्षितमित्युक्षितं नो वधीः पितरम् उत मातरम् प्रियामा नस्तनुवः रुद्ररीरिषः मानः तोकेतनये मानः आयुषिमा नो गोषु मानः अश्वेषुरीरिषः वीरान्मा नो रुद्रा भामितो वधीः हविष्मन्तो नमसा विधेमते आरात्ते गोघ्न उता
उत पूरुषघ्ने पुरुषघ्ने क्षयद्वीराय पूरुषघ्न इति पूरुषाघ्ने क्षयद्वीराय क्षयद्वीरायेति क्षयतु वीराय अस्मे ते अस्तु रक्षा च नो अधि च देवा ब्रूह्यधा च नः शर्म यच्छा विबरुहा इति द्विबरुहा श्रुतं गर्तसदं गर्तसदमिति गर्तासदं मृगन्न भीममुपहत्नुम् उग्रमित्युग्रं चरित्रे रुद्रा स्तवानो अन्यं ते अस्मद् निवपन्तु सेना इति सेनाः नो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अघायोरित्यघायोः स्थिरामघवद्भ्यः मघवद्भ्य इति मघवद्भ्यः मीढ्वस्तोकाय तनयाय मृडय मीढुष्टम शिवतम शिवतम शिवः शिवो नः सुमना भव भवेति भव वृक्ष आयुधं निधाय कृत्तिं वसानः आचर पिनाकं बिभ्रत् आगहि विकिरित विलोहित नमः नमस्ते अस्तु भगवः यास्ते सहस्रगुहेतयः हन्यमस्मत् निवपन्तु ता इति ताः सहस्रधा बाहुवोः बाहुवोस्तव हेतय इति हेतयः ईशानो भगवः भगव इति भगवः मुखाकृधि सहस्राणि सहस्रशः सहस्रश इति सहस्रशः रुद्राधि भूम्यामिति भूम्याम् सहस्रयोजने वा अवधन्वाणी तन्मसीति तन्मसि महत्यर्णवे अंतरिक्षे भवाः अधीत्यधि नीलग्रीवा इति नीलग्रीवाः शितिकण्ठा इति शितिकण्ठाः अधः क्षमाचराः नीलग्रीवा शितिकण्ठाः शितिकण्ठादिवम् दिवगो रुद्राः उपश्रिता इत्युपश्रिताः वृक्षेषु सस्पिञ्जराः नीलग्रीवा विलोहिताः विलोहिता इति विलोहिताः भूतानामधिपतयः अधिपतय इत्यधिपतयः विशिखास इति विशिखासः ये अन्येषु विविध्यन्ति पात्रेषु पात्रेषु पिबतः जनानि जनान् पथां पथिरक्षयः पथिरक्षय इति पथिरक्षयः यव्युध इति यव्युधः तीर्थानि प्रचरन्ति प्रचरन्ति इति प्रचरन्ति श्रुकावन्त इति श्रुकावन्तः य एतावन्तः च भूयागुंसः
च दिशः रुद्राविदस्थिरे तेषागुं सहस्रयोजने सहस्रयोजन इति सहस्रयोजने धन्वानि तन्मसि नमो रुद्रेभ्यः ये पृथिव्यां ये अन्तरिक्षे ये दिवि येषामन्नं वातो वरुषं इषवस्तेभ्यः दश प्राचीः दश दक्षिणा दश प्रतीचीः दशोदीचीः दशोर्ध्वाः तेभ्यो नमः तेनः मृळयन्तु ते यन्विष्मः यश्च नो द्वेष्टि तं वः जम्भे दधामि त्र्यम्बकं यजामहे सुगन्धिं सुगन्धिमिति सुगन्धिं उर्वारुकमिव बन्धनान् मृत्योः मुक्षीयमा अमृतादित्यमृताद् रुद्रो अग्नौ यो अप्सु अप्स्वित्यपुसु ओषधीषु यः रुद्रो विश्वा भुवना विवेश आविवेशेत्या विवेश रुद्राय नमः अस्तु अस्त्वेत्यास्तु अग्ना विष्णु इत्यग्ना विष्णु सजोषसेति सा जोषसा वर्धन्तु वर्धन्तु वा गिर इति गिरः वाजेभिरा गतमिति गतम् च मे प्रसवश्च च मे प्रयतिश्च च मे प्रसिद्धिः प्रसिद्धिरिति प्रसिद्धिः मे धीतिः च मे क्रतुश्च मे स्वरः च मे श्लोकश्च मे श्रावः च मे श्रुतिश्च मे ज्योतिः च मे सुवश्च मे प्राणः प्राण इति प्राणः मे पानः अपान इत्यपानः मे व्यानः व्यान इति व्यानः मे सुः च मे चित्तं च माधीतं आधीतमित्याधीतं मे वाक् च मे मनश्च मे क्रतुः च मे श्रोत्रं च मे दक्षः च मे बलं च मओजः च मे सहश्च मायुः च मे जरा च महात्मा च मे तनुश्च मे शर्मा च मे वर्म च मेऽङ्गानि च मे अस्थानि च मे परोगुंषे च मे शरीराणि च म इति मे आधिपत्यं च च मे मन्युश्च मे भामः च मे मेमः च मे मेम्भः च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे दाघुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च
च मे जगच्च मे धनं च मे वशश्च मे त्विषिः च मे क्रीडा च मे मोदः च मे जातं च मे जनिष्यमानं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यतु च मे सुखं च मे सुपथं च मे रुद्धं च मरुद्धिः च मे क्लुप्तं च मे क्लुप्तिः च मे मतिश्च मे सुमतिः सुमतिरिति सुमतिः म इति मे च मे मयश्च मे प्रियं च मे अनुकामश्च च मे कामश्च मे सौमनसः च मे भद्रं च मे श्रेयः च मे वस्यश्च मे यशः च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिः च मे विश्वं च मे महः च मे संविच्च च मे ज्ञात्रं च मे सुः च मे प्रसूश्च च मे सीरं च मे लयः च मे ऋतं च मे मृतं च मे अयक्ष्मं च मे नामयतु च मे जीवातुश्च मे दीर्घायुत्वं दीर्घायुत्वमिति दीर्घायुत्वं मे न मित्रं च मे अभयं च मे सुगं सुगमिति सुगं मे शयनं च मे सुषा च मे सुदिनं च मे इडा देवहोरिति देवाहुः यज्ञनिर्बृहस्पतिः बृहस्पतिरुक्था मदानि मदानीत्युक्था मदानि विश्वे देवाः सूक्तवाचः पृथिवी पृथिवी मातः दिगुंसेर्मधु मनिष्ये मधु जनिष्ये मधु वक्ष्यामि मधु वदिष्यामि मधुमतीं मधुमतीमिति मधुमतीभ्यो वाचमुद्यासम् शुश्रूषेण्यां मनुष्येभ्यस्तं देवा वन्दु शोभायै पितरः अनुमदन्तु मदन्तु दिशान्तिः नान्ये दिशाः नमो वृक्षेभ्यो नमः पशूनां पतये नमः विषीमते पथीनां पतये नमः विव्याधिने नमः हरिकेशाय नमः पुष्टानां पतये नमः ॐ जगदां पतये नमः ॐ रुद्राय तथा विने नमः
ఓం నమః సూతాయ నమః ఓం అహంత్యాయ నమః ఓం ఆంగే నమః ఓం నమో రోహితాయ నమః ఓం స్థపదయే వృక్ష ఓం వృక్షాణాం పతరే నమః ఓం నమో మంత్రిణే నమః ఓం వాణిజాయ నమః ఓం కక్షాణాం పదయే నమః ఓం నమో భవంతరే నమః ఓం వారివస్కృతాయ నమః ఓం ఓషధీనాం పతరే నమః ఓం నమ ఉచ్చైర్ఘోషాయ నమః ఓం ఆక్రందరతే నమః ఓం పత్తీనాం పదయే నమః ఓం నమః కృత్స్నవేతాయ నమః ఓం ధావతే నమః ఓం సత్వనాం పతరే నమః ఓం నమః సహమానాయ నమః ఓం నివ్యాధినే నమః ఓం యాధినీనాం పదయే నమః ఓం నమః కకుభాయ నమః ఓం నిషంగినే నమః ఓం స్థేనానాం పతరే నమః ఓం నమః కకుభాయ నమః ఓం ఇషుధిమతే నమః ఓం తస్కరాణాం పదయే నమః ఓం నమో వంచతే నమః ఓం పరివంచతే నమః ఓం స్థాయోనాం పతరే నమః ఓం నమో నిచేరవే నమః ఓం పరిసరాయ నమః ఓం అరణ్యానాం పదయే నమః ఓం నమః సృకావిభ్యో నమః ఓం జిఘాగూంసద్భ్యో నమః ఓం ముష్టతాం పతరే నమః ఓం నమో సిమద్భ్యో నమః ఓం నక్కంజరద్భ్యో నమః ఓం ప్రకృంతానాం పదయే నమః ఓం నమ పుష్ణీషిణే నమః ఓం గిరిచరాయ నమః ఓం కులంజానాం పతరే నమః ఓం నమ ఇషుమద్భ్యో నమః ఓం ధన్వావిభ్యశ్చ నమః ఓం భో నమః ఓం నమ ఆతన్వానేభ్యో నమః ఓం ప్రతిదధానేభ్యో నమః ఓం భో నమః ఓం నమ ఆయచ్చద్భ్యో నమః ఓం విసృజద్భ్యశ్చ నమః ఓం భో నమః ఓం ఓం నమోస్యద్భ్యో నమః ఓం విద్యద్భ్యశ్చ నమః ఓం భో నమః ఓం నమ ఆసీన ఆసీనేభ్యో నమః ఓం శయానేభ్యోష్టవో నమః ఓం భో నమః ఓం నమస్తిష్ట ఓం జాగ్రద్భ్యశ్చ నమః ఓం భో నమః నమస్తిష్ఠద్భ్యో నమః ఓం ధావద్భ్యశ్చ నమః ఓం భో నమః ఓం నమః సభాభ్యశ్చ ఓం సభాపతిభ్యశ్చ నమః ఓం భో నమః అశ్వేభ్యో నమః ఓం భో నమః ఓం వివిధ్యంతేభ్యశ్చ నమః ఓం నమో గణాభ్యో నమః ఓం భో నమః ఓం వృత్సవదిభ్యశ్చ నమః ఓం నమో వ్రాతేభ్యో నమః ఓం భో నమః ఓం గణపతిభ్యశ్చ నమః ఓం భో నమః ఓం నమో విరూపేభ్యో నమః ఓం విశ్వరూపేభ్యశ్చ నమః ఓం భో నమః ఓం నమో గణేభ్యో నమః ఓం క్షుల్లకేభ్యశ్చ నమః ఓం భో నమః ఓం నమో రథేభ్యో నమః ఓం రథేభ్యశ్చ నమః ఓం భో నమః ఓం నమో రథేభ్యో నమః ఓం రథపతిభ్యశ్చ నమః ఓం భో నమః సేనా సేనాభ్యో నమః ఓం సేనానిభ్యశ్చ నమః ఓం భో నమః ఓం నమః క్షత్రుభ్యో నమః ఓం సంగ్రహేతృభ్యశ్చ నమః ఓం భో నమః ఓం నమస్తక్షభ్యో నమః ఓం రథకారేభ్యశ్చ నమః ఓం భో నమః ఓం నమః కులాలేభ్యో నమః ఓం కర్మారేభ్యశ్చ నమః ఓం భో నమః ఓం నమః పుంజిష్టేభ్యో నమః ఓం నిషాదేభ్యశ్చ నమః ఓం భో నమః ఓం రోమభ్యో నమః ఓం ధన్వకృద్భ్యశ్చ నమః ఓం భో నమః ఓం నమో మృగయేభ్యో భ్యో నమః ఓం శ్వనిభ్యశ్చ నమః ఓం భో నమః ఓం నమః శ్వభ్యో నమః ఓం స్వపదిభ్యశ్చ నమః ఓం భో నమః ఓం నమో భవాయ చ నమః ఓం రుద్రాయ చ నమః ఓం నమః సర్వాయ చ నమః ఓం పశుపతయే చ నమః ఓం నమో నిగ్నగ్రీవాయ చ నమః ఓం కంఠాయ చ నమః ఓం నమః కవర్తినే చ నమః ఓం యుక్తకేశాయ చ నమః ఓం నమః సహస్రాక్షాయ చ నమః ఓం శతధన్వనే చ నమః ఓం నమో గిరిశాయ చ నమః ఓం శిపివిష్టాయ చ నమః ఓం నమో మేఢుష్టమాయ చ నమః ఓం విషుమతే చ నమః ఓం నమో హ్రస్వాయ చ నమః ఓం వామనాయ చ నమః ఓం నమో బృహతే చ నమః ఓం వర్షీయసే చ నమః ఓం నమో వృద్ధాయ చ నమః ఓం సంవృధ్వనే చ నమః ఓం నమో అగ్రిరాయ చ నమః ఓం ప్రథమాయ చ నమః ఓం నమ ఆశవే చ నమః ఓం అజిరాయ చ నమః ఓం నమ శీఘ్రాయ చ నమః ఓం శేయ చ నమః ఓం నమ ఓర్మ్యాయ చ నమః ఓం అవస్వన్యాయ చ నమః ఓం నమ స్రోతస్యాయ చ నమః ఓం ద్వీప్యాయ చ నమః ఓం నమో జ్యేష్ఠాయ చ నమః ఓం కనిష్ఠాయ చ నమః ఓం నమ పూర్వజాయ చ నమః ఓం అపరజాయ చ నమః ఓం నమో మధ్యమాయ చ నమః ఓం అపగల్భాయ చ నమః ఓం నమో జఘన్యాయ చ నమః ఓం బుద్ధియాయ చ నమః ఓభ్యాయ చ నమః ఓం ప్రతిసర్యాయ చ నమః ఓం నమో రామ్యాయ చ నమః ఓం నమ
ఓం నమో ఉర్వర్గాయ చ నమః ఓం కళ్యాయ చ నమః ఓం నమః శ్లోక్యాయ చ నమః ఓం అవసాన్యాయ చ నమః ఓం నమో వన్యాయ చ నమః ఓం కక్ష్యాయ చ నమః ఓం నమః శ్రవాయ చ నమః ఓం ప్రతిశ్రవాయ చ నమః ఓం నమః ఆశుషేణాయ చ నమః ఆశురథాయ చ నమః ఓం నమః శూరాయ చ నమః ఓం అవభిందతే చ నమః ఓం నమో వర్మిణే చ నమః ఓం వరూధినే చ నమః ఓం నమో బిల్మినే చ నమః ఓం కవచినే చ నమః ఓం నమః శ్రుతాయ చ నమః ఓం శృతసేనాయ చ నమః ఓం నమో దుందుభ్యాయ చ నమః ఓం ఆహనన్యాయ చ నమః ఓం నమో ధృష్టమే చ నమః ఓం ప్రమృషాయ చ నమః ఓం నమో దూతాయ చ నమః ఓం ప్రహిదాయ చ నమః ఓం నమో నిషంగిణే చ నమః ఓం నిషుధిమతే చ నమః ఓం నమస్తేక్ష్ణేషవే చ నమః ఓం ఆయుధినే చ నమః ఓం నమః స్వాయుధాయ చ నమః ఓం సుధన్వనే చ నమః ఓం నమః శ్రుత్యాయ చ నమః ఓం పథ్యాయ చ నమః ఓం నమః కాట్యాయ చ నమః ఓం నీప్యాయ చ నమః ఓం నమః సోద్యాయ చ నమః ఓం సరస్యాయ చ నమః ఓం నమో నాద్యాయ చ నమః ఓం వైశంతాయ చ నమః ఓం నమః యుప్యాయ చ నమః ఓం అవట్యాయ చ నమః ఓం నమో వర్ష్యాయ చ నమః ఓం అవర్ష్యాయ చ నమః ఓం నమో మేఘ్యాయ చ నమః ఓం విద్యుత్యాయ చ నమః ఓం నమ ఏధ్రియాయ చ నమః ఓం ఆదప్యాయ చ నమః ఓం నమో వాత్యాయ చ నమః ఓం రేష్మ్యాయ చ నమః ఓం నమో వాస్తవ్యాయ చ నమః ఓం వాస్తుపాయ చ నమః ఓం నమః సోమాయ చ నమః ఓం రుద్రాయ చ నమః ఓం నమస్తామ్రాయ చ నమః ఓం అరుణాయ చ నమః ఓం నమః శంగాయ చ నమః ఓం పశుపతయే చ నమః ఓం నమ ఉగ్రాయ చ నమః ఓం భీమాయ చ నమః ఓం నమో అగ్రే వధాయ చ నమః ఓం దూరే వధాయ చ నమః ఓం నమో హంత్రే చ నమః ఓం హనీయసే చ నమః ఓం నమో వృక్షేభ్యో నమః ఓం హరికేశేభ్యో నమః ఓం నమస్తారాయ నమః ఓం నమః శంభవే చ నమః ఓం మయోభవే చ నమః ఓం నమః శంకరాయ చ నమః ఓం మయస్కరాయ చ నమః ఓం నమః శివాయ చ నమః శివధరాయ చ నమః ఓం నమస్తీర్థ్యాయ చ నమః కూల్యాయ చ నమః ఓం నమః పార్యాయ చ నమః అపార్యాయ చ నమః ఓం నమః ప్రదరణాయ చ నమః ఓం ఉత్తరణాయ చ నమః ఓం నమః తార్యాయ చ నమః ఆలాద్యాయ చ నమః